श्रीगणपतिस्तोत्र जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवान् विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर् विघ्नाम्बुधेर्वाडवो विघ्नाधौघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगे तदृशे नमः अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिंश्च चतुर्भुजेति कविशदेवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनन्तचिद्रूपमयं गणेशं यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं
विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्नेभपञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्वाडवो विघ्नाधोघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः। खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगे तदृशे नमः अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिंश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनंत चिद्रूपमयं गणेशं यभेद भेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु
तमेकदन्तं शरणं व्रजामः। देवेन्द्रमौलिमन्दार मकरन्दकरुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः। एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहम्। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारे भवोद्भवेन भुवनं शेषेण धर्तुं धरं। पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात्सनागाननः। विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्नेभ पञ्चाननः। विघ्नोत्तुङ्गगिरिप्रभेदनपविर् विघ्नाम्बुधेर्वाडवो विघ्नाधौघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः। खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं। दन्ताघातविदारितारिरुधिरे सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं। गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरं तरङ्गितदृशे नमः। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं। दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय। विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि। श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व। गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः। अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिंश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः। अनंत चिद्रूपमयं गणेशं यभेद भेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै
तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः। एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं। पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात्सनागाननः। विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवान् विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पञ्चाननः। विघ्नोत्तुङ्गगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाधौघघन प्रचण्डवनो विघ्नेश्वरः पातु नः। खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं। गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगे तदृशे नमः। अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धेः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं। दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या। यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय। विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि। श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व। गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः। अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिंश्च चतुर्भुजेति कविशदेवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः। अनन्तचिद्रूपमयं गणेशं यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं
तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्दकरुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पञ्चशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्नेभपञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्वाडवो विघ्नाधोघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरं तरङ्गे तदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धेः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन् वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनंत चिद्रूपमयं गणेशं यभेद भेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभां तमेकं
सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्दकरुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पञ्चशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्नेभपञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्वाडवो विघ्नाधौघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरे सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरं तरङ्गितदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धेः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिंश्च चतुर्भुजेति कवीशदेवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनन्तचिद्रूपमयं गणेशं यभेदभेदादिविहीनमाद्यं
हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लंबोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणैकतरणिर्विघ्नाटवी हव्यवान् विघ्नव्यालकुलाभिमानगरुडो विघ्नेभपञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर् विघ्नाम्बुधेर्वाडवो विघ्नाधौघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरङ्गितदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धेः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दीजनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिश्च चतुर्भुजेति
कविशदेवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनन्तचिद्रूपमयं गणेशं यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्दकरुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदरगजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पञ्चशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्नेभपञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर्विघ्नाम्बुधेर्वाडवो विघ्नाधोघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरं तरङ्गे तदृशे नमः अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धेः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दीजनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन
वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदंत एवं त्यजत प्रभीति अनेक विघ्नांतक वक्रतुंड स्वसंज्ञवासिश्च चतुर्भुजेति कवीश देवांतक नाशकारिन् वदंत एवं त्यजत प्रभीति अनंत चिद्रूपमयं गणेशं यभेद भेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वाधिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवान् विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाधौघघन प्रचण्डभवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरे सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरं तरङ्गे तदृशे नमः अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि
श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिंश्च चतुर्भुजेति कविशदेवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनन्तचिद्रूपमयं गणेशं यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लंबोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पंचशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमानगरुडो विघ्नेभ पञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदनपविर् विघ्नाम्बुधेर्वाडवो विघ्नाधोघघनप्रचण्डभवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूर तरंगे तदृशे नमः अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सहितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये
विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिश्च चतुर्भुजेति कवीश देवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनंत चिद्रूपमयं गणेशं यभेद भेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर जेतुं यस्त्रिपुरं हरेण हरिणा व्याजाद्वलिं वघ्नता स्रष्टुं वारि भवोद्भवेन भुवनं शेषेण धर्तुं धरं पार्वत्या महिषासुरप्रमथने सिद्धाधिपः सिद्धये ध्यातः पञ्चशरेण विश्वजितये पायात्सनागाननः विघ्नध्वान्तनिवारणे कतरणिर्विघ्नाटवी हव्यवाड् विघ्नव्यालकुलाभिमान गरुडो विघ्नेभ पञ्चाननः विघ्नोत्तुङ्गगिरिप्रभेदन पविर विघ्नाम्बुधेर्वाडवो विघ्नाधौघघन प्रचण्डवनो विघ्नेश्वरः पातु नः खरवं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दनमदगन्धलुब्धमदुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरेः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामदं गजाननाय महसे प्रत्योहतिमिरच्छिदे अपार करुणापूरं तरंगे तदृशे नमः अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे श्वेतांगं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धौ रत्नदीपैः सुरनरतिलकं रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशाब्जाभयवरमनसं चन्द्रमौलिं त्रिनेत्रं ध्यायेच्छान्तर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम् आवाहयेतं गणराजदेवं
रक्तोत्पलाभासमशेषवन्द्यं विघ्नान्तकं विघ्नहरं गणेशं भजामि रौद्रं सगितं च सिद्ध्या यं ब्रह्मवेदान्तविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विश्वोद्गतेः कारणमीश्वरं वा तस्मै नमो विजविनाशनाय विघ्नेशवीर्याणि विचित्रकाणि वन्दी जनैर्मागधकैः स्मृतानि श्रुत्वा समुत्तिष्ठ गजानन त्वं ब्राह्मे जगन्मङ्गलकं कुरुस्व गणेश हेरम्ब गजाननेति महोदर स्वानुभव प्रकाशेन वरिष्ठ सिद्धि प्रिय बुद्धिनाथ वदन्त एवं त्यजत प्रभीतिः अनेक विघ्नान्तक वक्रतुण्ड स्वसंज्ञवासिश्च चतुर्भुजेति कवीशदेवान्तकनाशकारिन् वदन्त एवं त्यजत प्रभीतिः अनन्तचिद्रूपमयं गणेशं यभेदभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वाधिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूता मायातया संरचितं च विश्वं नागात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकमूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन नौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः देवेन्द्रमौलिमन्दार मकरन्द करुणारुणाः विघ्नान् हरन्तु हेरम्ब चरणाम्बुजरेणवः एकदन्तं महाकायं लम्बोदर गजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहं यदक्षरं पदं भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर।